कबलित कबलिततमस्काण्डास्तुण्डीरमण्डलमण्डनाः सरसिजवनी सन्तानामरुं तुदशेखराः सरसिजवनि सन्तानामरुं तुदशेखरा नयनसरणिर्नेदीयांसः कदानुभवन्ति मे नयनसरणिर्नेदीयांसः कदानुभवन्ति मे तरुणजलदस्यामा शंभोस्तपः फलविभ्रमाः तरुणजलदस्यामा शं भोस्तपः फलविभ्रमाः दीनं मीनध्वजस्य मुखश्रिया अचरममिषुन्दीनं मीनध्वजस्य मुखश्रिया सरसिज भुवो यानं लानं गतेन च मञ्जुना सरसिजभुवो यानं लानं गतेन च मञ्जुना त्रिदश सदसामन्नं खिन्नं गिरा च वितन्वती त्रिदश सदसामन्नं खिन्नम् गिराज वितन्वती तिलकयति सा कं पातिरं त्रिलोचन सुन्दरि तिलकयति साकं पातिरं त्रिलोचन जननि भुवने चक्रं येघं कियं तमनेघसं जननि भुवने चक्रं येघं कियं तमनेघसं कुपुरुषकरभ्रष्टैर्दुष्टैर्धनैरुदरं भरिः कुपुरुषकरभ्रष्टैर्दुष्टैर्धनैरुदरं भरिः तरुणकरुणे तन्द्राशून्ये तरङ्गयलोचने तरुणकरुणे तन्द्राशून्ये तरङ्गयलोचने नमतिमयिते किञ्चित् काञ्चीपुरी मणिदीपिके नमति मयिते किञ्चित् काञ्चीपुरी मणिदीपिके मुनिजनमनः पेटीरत्नं स्फुरत् करुणानटी मुनिजनमनः पेटीरत्नं स्फुरत् विहरणकला विहरणकलागेहं काञ्चीपुरी मणिभूषणम् विहरणकलागेहं काञ्चीपुरीमणिभूषणं काञ्चीपुरीमणिभूषणम् जगति महतो मोहव्याधेन्नृणां परमौषधम् जगति महतो मोहव्याधेनृणां परमौषधम् पुरहरदृशां साफल्यं मे पुरः परिदृम्भताम् पुरहरदृशान् साफल्यं मे पुरः परिजृम्भतां मुनिजनमनोधाम्ने थाम्ने वचोमय जाह्नवी मुनिजनमनोधाम्ने थाम्ने वचोमय जाह्नवी हिमगिरितटः प्राग्भागायाक्षराय परात्मने हिमगिरितटः प्राग्भागायाक्षराय त्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचना विहरणजुषे काञ्चीदेशे महेश्वरलोचना त्रितय सरसक्रीडा सौधाङ्गणाय नमो नमः त्रितय सरसक्रीडा सौधाङ्गणाय नमो नमः मरकतरुचां प्रत्यादेशं महेश्वरचक्षुषां मरकतरुचां प्रत्यादेशं महेश्वरचक्षुषाम् अमृतलहरी पूरं पारं भवाख्यपयो निधेः अमृतलहरी पूरं पारं भवाख्यपयो सुचरितफलं काञ्चीभाजो जनस्य पचेळिमं सुचरितफलं काञ्चीभाजो जनस्य पचेळिमं हिमसिखरिणो वंशस्यैकं वतं समुपास्महे हिमसिखरिणो वंशस्यैकं वतं समुपास्महे प्रणमनदिनारम्भे प्रणमनदीनारम्भे सखितावके णमनदीनारम्भे कम्पानदीसखितावके सरसकवितोन्मेषः पूषा सतां समुदं चितः सरसकवितोन्मेषः पूषा सतां समुदं चितः प्रतिभट महाप्रौढ प्रोद्यत्कवित्वकुमुद्वतीं प्रतिभट महाप्रौढ प्रोद्यत्कवि कुमुद्वतीं नयति तरसा निद्रामुद्रां मुद्रां नगेश्वर कन्यके नयति तरसा निद्रा मुद्रां नगेश्वर कन्यके शमितजडिमारम्भा कम्पातटीनिकटे चरी शमित जडिमारम्भा कम्पातटी निकटेचरी निहत दुरितस्तो निहतदुरितस्तोमा सो फलितसुमनो वाञ्छ पाञ्चायुधि परदेवता फलितसुमनो वाञ्छ पाञ्चायुधि परदेवता सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी मम तु धिषणापीड्या जाड्यातिरेककथं त्वया मम तु धिषणापीड्या जाड्यातिरेककथं त्वया कुमुद मैत्री पात्रीवतं सितकुन्तलां कुमुदसुषुमा मैत्रीपात्रीवतं सितकुन्तलां जगति समितस्तंभां कं पानदी निलयामसौ जगति समितस्तम्भां कं पानदी निलयामसौ श्रयति हि गळत् तन्द्रा चन्द्रावतं स सधर्मिणि श्रयति हि गळत्तन्द्र चन्द्रावतं स सधर्मिणि परिमल परिपाकोद्रेकं पयोमुचिकांचने शिखरिणि पयो पुनर्द्वैधीभावं शिन्यरुणातपम् शिखरिणि पुनर्द्वैधीभावं शशिन्यरुणातपम् अपि च जनयन् कम्बोर्लक्ष्मि मनं गुनिकोऽप्यसौ अपि च जनयन् कम्बोर्लक्ष्मि मनं गुनिकोऽप्यसौ कुसुमधनुषः काञ्चीदेशे च कास्ति पराक्रमः कुसुमधनुषः काञ्चीदेशे च कास्ति पराक्रमः पुरदमयितुर्वामोत्सङ्गस्थले नरसंज्ञया पुरदमयितुर्वामोत्सङ्गस्थले नरसंज्ञया काञ्ची काञ्चीपुरोदरसीमया रसकविताभाजा काञ्ची पुरोदरसीमया तटपरिसरैर्निहाराद्रिर्वचोभिरकृत्रिमैः तटपरिसरैर्निहाराद्रिः वचोभिरकृत्रिमैः किमिव न तुलामस्मच्चेतो महेश्वरि गाहते किमिव न तुलामस्मच्चेतो महेश्वरि गाहते नयनयुगली मास्माकीनां कदा नुफले ग्रहीम् नयनयुगली मास्माकीनां कदा नुफले ग्रहीम् विदधति गतौ व्याकुर्वाणा गजेन्द्रचमत्क्रियाम् विदधति गतो व्या कुर्वाणा गजेन्द्रचमत्क्रियां मरकतरुचो माहे सानघनस्तननमृता मरकतरुचो माहे सान घनस्तननमृताः सुकृतविभवाः प्राञ्च कां जीवतं सधुरन्धरा सुकृतविभवाः प्राञ्च काञ्चीवतं सधुरं धरा मनसि जयसः पारं पर्यम् मरन्दझरी स्रुवाम् मनसि जयसः पारम्पर्यं मरन्दझरी स्रुवाम् कविकुलगिरां कन्दम् कम्पानदीतटमण्डनम् कविकुलगिरां कन्दं कम्पानदीतटमण्डनं मधुरललितं मत्कं चक्षुर्मनीषिमनोहरं मधुरललितं मत्कं चक्षुर्मनीषिमनोहरं पुरविजयिनः सर्वस्वं तत्पुरस्कुरुते कदा पुरविजयिनः सर्वस्वं तत्पुरस्कुरुते कदा शिथिलित तमोलीलां नीलारविन्द विलोचना शिथिलित तमोलीलां नीलारविन्द विलोचना श्रीकामकोटिमुपास्महे दहन श्रीकामकोटिमुपास्महे करधृतलसच्चूलाम् कामारिचित्तमनोहरां करधृतलसच्छूलां कामारिचित्तमनोहरां मनसि च कृपा लीलां लोलाळकामलिके क्षणां मनसि च कृपा क्षणां कविकुलवचः कला लीलाशाला कविकुलवचः कैरववनी शरद्योस्नाधारा शशधर शिशुश्लाघ्यमुकुटी शरद्योत्स्नाधारा शशधर शिशुश्लाघ्यमुकुटी पुनीतेनः कम्पापुलिनतटसौहार्दतरला पुनीते नः कम्पापुलिनतटसौहार्दतरला कदा चक्षुर्मार्गं कनकगिरिधानुष्कमहिषी कदा चक्षुर्मार्गं कनकगिरिधानुष्कमहिषी नमस्तान्नम्रेभ्यस्तनगरिमगर्वेण गुरुणा नमस्तान्नम्रेभ्यस्तन गरिमगर्वेण गुरुणा दधानेभ्यश्चाभरणन्दिशिशिरम् दधानेभ्यश्चडा भरणमृतस्य दिशिशिरम् सदा वास्तव्येभ्यः कम्पाख्यसरितो सदा वास्तव्येभ्यः सविधभुवि कम्पाख्यसरितो यशो व्यापारेभ्यः सुकृतविभवेभ्यः पशुपतेः यशो व्यापारेभ्यः सुकृतविभवेभ्यः पशुपतेः असूयन्ती काचिन् मरकतरुचो नाकिमुकुटी असूयन्ती काचिन् मरकतरुचो नाकिमुकुटी कदम्बं चुम्बन्ती चरणनखचन्द्रांशुपटलैः कदम्बं चुम्बन्ती चरणनखचन्द्रांशुपटलैः तमोमुद्रां विद्रावयतु मम काञ्चीनिलयना तमोमुद्रां विद्रावयतु मम निलयना हरोत्सङ्ग्रीमन्मणिगृहमहादीपकलिका हरोत्सङ्गश्रीमन्मणिगृहमहादीपकलिका अनाद्यन्ता काचित् सुजन नयनानन्दजननी अनाद्यन्ता काचित् सुजन नयनानन्दजननी निरुन्धाना कान्तिं निजरुचिबिलासैर्जलमुचां निरुन्धाना कान्तिं निजरुचिविलासैर्जलमुचाम् स्मरारे स्तारल्यं मनसि जनयन्ति स्मयमहो स्मरारेस्तारल्यं मनसि जनयन्ति स्मयमहो गलत्कं पाशं पा परिलसति कं पा परिसरे गळत्कं पाशं पा कं पा सुधा डिण्डीरश्रीस्मितरुचिषु सुधामितरुचिषु तुण्डीर विषयम् परिष्कुर्वाणा सौ परिहसित स्तनाभ्यामानं रास्तभगयतु मे काङ्क्षित स्तनाभ्यामानं रास्तभगयतु मे काङ्क्षिततरुं दृशामयषानि नां सुकृतफलपाण्डित्यगरिमा दृसामयिषानि नां सुकृतफलपाण्डित्यगरिमा कृपाधारा द्रोणी कृपणधिषणानां प्रणमतां कृपाधारा द्रोणी कृपणधिषणानां प्रणमताम् निहन्त्री निहन्त्रीसन्तापं निगममुकुटोत्तं सकलिका निहन्त्री निहन्त्रीसन्तापं निगममुकुटोत्तं सकलिका परा काञ्चीलीला परिचयवती पर्वतसुता परा काञ्चीलीला परिचयवती पर्वतसुता गिरां देवी देवी गिरिसपरतन्त्रा विजयते गिरां देवी देवी गिरिसपरतन्त्रा विजयते कवित्वश्रीकन्धस्सुकृतपरिपाटी हिमगिरेः कवित्वश्रीकन्धस्सुकृतपरिपाटी हिमगिरे विधात्री विश्वेषां विषमसरवीरध्वजपटी विधात्री विश्वेषां विषमसरवीरध्वजपटी सखी कं पानद्याः पदहसित पाथोजयुगली सखी कम्पानद्याः पदहसित पाथोजयुगली पुराणी पायान् साम्राज्य पदवी पुराणी पाया नः साम्राज्य पदवी दरिद्राणां मध्ये दरदलिततापिं च सुषमाः दरिद्राणां मध्ये सुषमाः स्तना भोग काङ्कितकचाः भोगक्लान्तास्तरुण हरिणां काङ्कितकचाः का हराधीना नानाविबुधमुकुटि चुम्बितपदाः हराधीनानाविबुधमुकुटि ना चुम्बितपदाः कदा कम्पातीरे कथय विहरामो गिरिसुते कदा कम्पातीरे कथय विहरामो गिरिसुते वरीवर्तुस्थेमा त्वयि मम गिरां देवि मनसो वरीवर्तुस्थेमा त्वयि मम गिरां देवि मनसो नरीनर्तु प्रौढा वदनकमले वाक्यलहरी नरी नर्तो प्रौढा वदन कमले वाक्यलहरी चरिचर्तु प्रज्ञा जननि जडिमान परजने चरि प्रज्ञा जननि जडिमान परजने सरी सर्तो स्वैरं जननि मयि कामाक्षि करुणा सरी स्वैरं जननि मयि कामाक्षि करुणा क्षणा कामाक्षि भ्रमर सुषमा क्षणाते कामाक्षि भ्रमर सुषमाशिक्षणगुरुः कटाक्षव्याक्षेपो मम भवतु मोक्षाय विपदां कटाक्षव्याक्षेपो मम भवतु मोक्षाय विपदां नरी नर्तु स्वैरं वचनलहरी निर्जरपुरी नरी नर्तु स्वैरम् वचन निर्जरपुरी निर्जर पुरी सरिद्विचि मम सदा सरिद्विचि कर्णपटुरास्ये मम सदा पुरस्तान् भूय प्रसमन परस्तान् मम रुजाम् पुरस्तान्मे भूय प्रशमन परस्तान् मम रुजाम् प्रचारस्ते कम्पातटविहृति सम्पादिनि दृशोः प्रचारस्ते कम्पातटविहृति सम्पादिनि दृशोः इमां याच्ञा मूरीकुरु सपदि दूरीकुरुतमः इमां याच्ञा मूरी कुरु सपदि दूरीकुरुतमः परिपाकं कं सपदि बुधलोकं च नय मां परिपाकं मत्कं सपदि बुधलोकं च नय माम्